ओम् अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो जोऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। नमः शिवायेति बीजम् शिवतराजेति शक्तिः नमः सोमाजेति कीलकम् श्रीसाम्ब परमेश्वर प्रीत्यर्थे जपे विनियोगः। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः चातुर्मास्यात्मने मध्यमाभ्याम् नमः निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्याम् नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषटे निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्टोमात्मने नेत्रत्रयाय भूषटे सर्वक्रत्वात्मने अस्त्राय फटे भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरते ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जपन् ध्याने दीप्सितसिद्धजे ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाश्कपर्दाकलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषाः प्रणतभजहराः शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णम् चिदानन्दम् सदाशिवमहम् भजे। ॐ शान्तिः शान्तिः शान्तिः।